ನಮೋಕಾರ ಮಂತ್ರ ಧ್ಯಾನಕ್ಕೆ ಸ್ವಾಗತ. ಪ್ರಿಯ ಶ್ರೋತೃಗಳೇ, ನಿಮಗೆ ಈ ಶಾಂತಿಯುತ ಕ್ಷಣಕ್ಕೆ ಹೃತ್ಪೂರ್ವಕ ಸ್ವಾಗತ. ಈ ಪವಿತ್ರ ಸಮಯದಲ್ಲಿ ನಾವು ನಮ್ಮ ಮನಸ್ಸನ್ನು ಶಾಂತಗೊಳಿಸಿ ಆತ್ಮಶುದ್ಧಿಯ ಮಾರ್ಗದಲ್ಲಿ ಹೆಜ್ಜೆ ಇಡಲಿದ್ದೇವೆ. ನಮೋಕಾರ ಮಂತ್ರವು ಜೈನ ಧರ್ಮದ ಅತ್ಯಂತ ಪವಿತ್ರ ಹಾಗೂ ಶಕ್ತಿಯುತ ಮಂತ್ರವಾಗಿದೆ. ಇದು ಯಾವುದೇ ವ್ಯಕ್ತಿಯನ್ನು, ದೇವರನ್ನು ಅಥವಾ ನಿರ್ದಿಷ್ಟ ರೂಪವನ್ನು ಪ್ರಾರ್ಥಿಸುವುದಿಲ್ಲ. ಆದರೆ ಇದು ಶ್ರೇಷ್ಠ ಗುಣಗಳನ್ನು ಹೊಂದಿರುವ ಆತ್ಮಗಳಿಗೆ ನಮಸ್ಕಾರ ಮಾಡುವ ಮಂತ್ರವಾಗಿದೆ. ಈ ಮಂತ್ರವು 5 ಪರಮಾತ್ಮ ಗುಣಗಳಿಗೆ ನಮಸ್ಕಾರ ಸಲ್ಲಿಸುತ್ತದೆ: ಅರಿಹಂತರು, ಸಿದ್ಧರು, ಆಚಾರ್ಯರು, ಉಪಾಧ್ಯಾಯರು ಮತ್ತು ಎಲ್ಲಾ ಸಾಧುಗಳಿಗೆ. ಈ ಮಂತ್ರದ ಪ್ರತಿಯೊಂದು ಪದವು ನಮ್ಮ ಮನಸ್ಸನ್ನು ಶುದ್ಧಗೊಳಿಸುತ್ತದೆ, ನಮ್ಮ ಆಲೋಚನೆಗಳನ್ನು ಸುಧಾರಿಸುತ್ತದೆ ಮತ್ತು ಆತ್ಮಶಾಂತಿಯನ್ನು ನೀಡುತ್ತದೆ. ಇದೀಗ ನಿಮ್ಮ ದೇಹವನ್ನು ಆರಾಮದಾಯಕ ಸ್ಥಿತಿಯಲ್ಲಿ ಇರಿಸಿ. ಕಣ್ಣುಗಳನ್ನು ನಿಧಾನವಾಗಿ ಮುಚ್ಚಿ ಮತ್ತು ನಿಮ್ಮ ಉಸಿರಾಟದ ಮೇಲೆ ಗಮನಹರಿಸಿ. ಆಳವಾದ ಉಸಿರನ್ನು ತೆಗೆದುಕೊಳ್ಳಿ. ಮತ್ತೆ ನಿಧಾನವಾಗಿ ಬಿಡಿ. ಮತ್ತೊಮ್ಮೆ ಆಳವಾಗಿ ಉಸಿರೆಳೆಯಿರಿ ಮತ್ತು ನಿಧಾನವಾಗಿ ಹೊರಬಿಡಿ. ನಿಮ್ಮ ಮನಸ್ಸಿನಲ್ಲಿರುವ ಎಲ್ಲಾ ಚಿಂತೆಗಳನ್ನು ಬಿಡಿ. ಈ ಕ್ಷಣವನ್ನು ಸಂಪೂರ್ಣವಾಗಿ ಅನುಭವಿಸಿ. ಈಗ ನಿಮ್ಮ ಮನಸ್ಸು ಶಾಂತವಾಗಿದೆ. ನಿಮ್ಮ ಆತ್ಮ ಸ್ಥಿರವಾಗಿದೆ. ಈ ಶಾಂತಿಯುತ ಸ್ಥಿತಿಯಲ್ಲಿ ನಾವು ಒಟ್ಟಾಗಿ ನಮೋಕಾರ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಜಪಿಸಲಿದ್ದೇವೆ. ಪ್ರತಿಯೊಂದು ಜಪವೂ ನಿಮ್ಮ ಆತ್ಮವನ್ನು ಶುದ್ಧಗೊಳಿಸುತ್ತದೆ, ನಿಮ್ಮ ಜೀವನದಲ್ಲಿ ಶಾಂತಿ, ಸಂತೋಷ ಮತ್ತು ಸಮತೋಲನವನ್ನು ತರಲಿದೆ. ಬನ್ನಿ, ಭಕ್ತಿ, ಶ್ರದ್ಧೆ ಮತ್ತು ಏಕಾಗ್ರತೆಯಿಂದ 108 ಸಲ ನಮೋಕಾರ ಮಂತ್ರವನ್ನು ಜಪ ಮಾಡೋಣ. ಜೈ ಜಿನೇಂದ್ರ. ಓಂ ನಮೋ ಅರಿಹಂತಾಣಂ, ನಮೋ ಸಿದ್ಧಾಣಂ, ನಮೋ ಆಯಿರ್ಯಾಣಂ, ನಮೋ ಉವಜಾಯಾಣಂ, ನಮೋ ನೋಯೇ ಸೌವಸಾಹೂಣಂ. ಏಸೋ ಪಂಚಣಮೋಕ್ಕಾರೋ ಸೌವ ಪಾವಪಣಾಸಣೋ ಮಂಗಳಾಣಂಚ ಸೌಯೇಸಿ ಪಢಮಂ ಹವಯಿ ಮಂಗಲಂ. ಪಢಮಂ ಹವಯಿ ಮಂಗಲಂ, ಪಢಮಂ ಹವಯಿ ಮಂಗಲಂ. ಓಂ ನಮೋ ಅರಿಹಂತಾಣಂ, ನಮೋ ಸಿದ್ಧಾಣಂ, ನಮೋ ಆಯಿರ್ಯಾಣಂ, ನಮೋ ಉವಜಾಯಾಣಂ, ನಮೋ ನೋಯೇ ಸೌವಸಾಹೂಣಂ. ಏಸೋ ಪಂಚಣಮೋಕ್ಕಾರೋ ಸೌವ ಪಾವಪಣಾಸಣೋ ಮಂಗಳಾಣಂಚ ಸೌಯೇಸಿ ಪಢಮಂ ಹವಯಿ ಮಂಗಲಂ. ಪಢಮಂ ಹವಯಿ ಮಂಗಲಂ, ಪಢಮಂ ಹವಯಿ ಮಂಗಲಂ. ಓಂ ನಮೋ ಅರಿಹಂತಾಣಂ, ನಮೋ ಸಿದ್ಧಾಣಂ, ನಮೋ ಆಯಿರ್ಯಾಣಂ, ನಮೋ ಉವಜಾಯಾಣಂ, ನಮೋ ನೋಯೇ ಸೌವಸಾಹೂಣಂ. ಏಸೋ ಪಂಚಣಮೋಕ್ಕಾರೋ ಸೌವ ಪಾವಪಣಾಸಣೋ ಮಂಗಳಾಣಂಚ ಸೌಯೇಸಿ ಪಢಮಂ ಹವಯಿ ಮಂಗಲಂ. ಪಢಮಂ ಹವಯಿ ಮಂಗಲಂ, ಪಢಮಂ ಹವಯಿ ಮಂಗಲಂ. ಓಂ ನಮೋ ಅರಿಹಂತಾಣಂ, ನಮೋ ಸಿದ್ಧಾಣಂ, ನಮೋ
आयिर्याणं नमो उवज्जायाणं नमो नो ये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेसी पढमं हवयि मङ्गलम् पडमं हवये मङ्गलम् पडमं हवये मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवज्जायाणं नमो नो ये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेसी पढमं हवयि मङ्गलम् पडमं हवये मङ्गलम् पडमं हवये मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवज्जायाणं नमो नो ये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेसी पढमं हवयि मङ्गलम् पडमं हवये मङ्गलम् पडमं हवये मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवज्जायाणं नमो नो ये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेसी पढमं हवयि मङ्गलम् पडमं हवये मङ्गलम् पडमं हवये मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवज्जायाणं नमो नो ये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेसी पढमं हवयि मङ्गलम् पडमं हवये मङ्गलम् पडमं हवये मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवज्जायाणं नमो नो ये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेसी पढमं हवयि मङ्गलम् पडमं हवये मङ्गलम् पडमं हवये मङ्गलम्
सिद्धाणं नमो आयिर्याणं नमो उवजायाणं नमो लोये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेसी पढमं हवयि मङ्गलम् पडमं हवये मङ्गलम् पडमं हवये मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवजायाणं नमो लोये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेसी पढमं हवयि मङ्गलम् पडमं हवये मङ्गलम् पडमं हवये मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवजायाणं नमो लोये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेसी पढमं हवयि मङ्गलम् पडमं हवये मङ्गलम् पडमं हवये मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवजायाणं नमो लोये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेसी पढमं हवयि मङ्गलम् पडमं हवये मङ्गलम् पडमं हवये मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवजायाणं नमो लोये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेसी पढमं हवयि मङ्गलम् पडमं हवये मङ्गलम् पडमं हवये मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवजायाणं नमो लोये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेसी पढमं हवयि मङ्गलम् पडमं हवये
मङ्गलम् परमं हवै मङ्गलम् ॐ नमो अरिहन्ताणम् नमो सिद्धाणम् नमो आयिर्याणम् नमो उवज्जायाणम् नमो लोये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणञ्च सौयेसी पढमं हवै मङ्गलम् परमं हवै मङ्गलम् परमं हवै मङ्गलम् ॐ नमो अरिहन्ताणम् नमो सिद्धाणम् नमो आयिर्याणम् नमो उवज्जायाणम् नमो लोये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणञ्च सौयेसी पढमं हवै मङ्गलम् परमं हवै मङ्गलम् परमं हवै मङ्गलम् ॐ नमो अरिहन्ताणम् नमो सिद्धाणम् नमो आयिर्याणम् नमो उवज्जायाणम् नमो लोये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणञ्च सौयेसी पढमं हवै मङ्गलम् परमं हवै मङ्गलम् परमं हवै मङ्गलम् ॐ नमो अरिहन्ताणम् नमो सिद्धाणम् नमो आयिर्याणम् नमो उवज्जायाणम् नमो लोये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणञ्च सौयेसी पढमं हवै मङ्गलम् परमं हवै मङ्गलम् परमं हवै मङ्गलम् ॐ नमो अरिहन्ताणम् नमो सिद्धाणम् नमो आयिर्याणम् नमो उवज्जायाणम् नमो लोये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणञ्च सौयेसी पढमं हवै मङ्गलम् परमं हवै मङ्गलम् परमं हवै मङ्गलम् ॐ नमो अरिहन्ताणम् नमो सिद्धाणम् नमो आयिर्याणम् नमो उवज्जायाणम् नमो लोये सौवसाहूणम्
ऐसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेशी पढमं हवै मङ्गलम् पडमं हवै मङ्गलम् पडमं हवै मङ्गलम् ॐ नमो अरिहन्ताणम् नमो सिद्धाणम् नमो आयिर्याणम् नमो उवजायाणम् नमो लोये सौवसाहूणम् ऐसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेशी पढमं हवै मङ्गलम् पडमं हवै मङ्गलम् पडमं हवै मङ्गलम् ॐ नमो अरिहन्ताणम् नमो सिद्धाणम् नमो आयिर्याणम् नमो उवजायाणम् नमो लोये सौवसाहूणम् ऐसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेशी पढमं हवै मङ्गलम् पडमं हवै मङ्गलम् पडमं हवै मङ्गलम् ॐ नमो अरिहन्ताणम् नमो सिद्धाणम् नमो आयिर्याणम् नमो उवजायाणम् नमो लोये सौवसाहूणम् ऐसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेशी पढमं हवै मङ्गलम् पडमं हवै मङ्गलम् पडमं हवै मङ्गलम् ॐ नमो अरिहन्ताणम् नमो सिद्धाणम् नमो आयिर्याणम् नमो उवजायाणम् नमो लोये सौवसाहूणम् ऐसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेशी पढमं हवै मङ्गलम् पडमं हवै मङ्गलम् पडमं हवै मङ्गलम् ॐ नमो अरिहन्ताणम् नमो सिद्धाणम् नमो आयिर्याणम् नमो उवजायाणम् नमो लोये सौवसाहूणम् ऐसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेशी पढमं हवै मङ्गलम् पडमं हवै मङ्गलम् पडमं हवै मङ्गलम् ಗಿದೆ
नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवज्जायाणं नमो लोये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेसी पढमं हवयि मङ्गलम् पडमं हवये मङ्गलम् पडमं हवये मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवज्जायाणं नमो लोये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेसी पढमं हवयि मङ्गलम् पडमं हवये मङ्गलम् पडमं हवये मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवज्जायाणं नमो लोये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेसी पढमं हवयि मङ्गलम् पडमं हवये मङ्गलम् पडमं हवये मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवज्जायाणं नमो लोये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेसी पढमं हवयि मङ्गलम् पडमं हवये मङ्गलम् पडमं हवये मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवज्जायाणं नमो लोये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेसी पढमं हवयि मङ्गलम् पडमं हवये मङ्गलम् पडमं हवये मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवज्जायाणं नमो लोये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो
मङ्गलाणं च सौयेसि पढमं हवै मङ्गलम् पडमं हवै मङ्गलम् पडमं हवै मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवज्जायाणं नमो लोये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेसि पढमं हवै मङ्गलम् पडमं हवै मङ्गलम् पडमं हवै मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवज्जायाणं नमो लोये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेसि पढमं हवै मङ्गलम् पडमं हवै मङ्गलम् पडमं हवै मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवज्जायाणं नमो लोये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेसि पढमं हवै मङ्गलम् पडमं हवै मङ्गलम् पडमं हवै मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवज्जायाणं नमो लोये सौवसाहूणम् एसो पञ्च ಆಗಿದೆ. ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवज्जायाणं नमो लोये सौवसाहूणम् एसो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेसि पढमं हवै मङ्गलम् पडमं हवै मङ्गलम् पडमं हवै मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवज्जायाणं नमो लोये सौवसाहूणम् एसो पञ्चणमोक्कारो सौ
सौवपावपणासनो मङ्गलाणं च सौयेशी पढमं हवै मङ्गलम् पडमं हवै मङ्गलम् पडमं हवै मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवज्जायाणं नमो लोये सौवसाहूणम् एषो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेशी पढमं हवै मङ्गलम् पडमं हवै मङ्गलम् पडमं हवै मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवज्जायाणं नमो लोये सौवसाहूणम् एषो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेशी पढमं हवै मङ्गलम् पडमं हवै मङ्गलम् पडमं हवै मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवज्जायाणं नमो लोये सौवसाहूणम् एषो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेशी पढमं हवै मङ्गलम् पडमं हवै मङ्गलम् पडमं हवै मङ्गलम् ॐ नमो अरिहन्ताणं नमो सिद्धाणं नमो आयिर्याणं नमो उवज्जायाणं नमो लोये सौवसाहूणम् एषो पञ्चणमोक्कारो सौवपावपणासनो मङ्गलाणं च सौयेशी पढमं हवै मङ्गलम् पडमं हवै मङ्गलम् पडमं हवै मङ्गलम्